નમસ્કાર મિત્રો, જય શ્રી કૃષ્ણ. સ્વાગત છે ફરી એક વખત આપનું આપણી યુટ્યુબ ચેનલ ભક્તિ કીર્તન સંગ્રહમાં. મિત્રો, આજના આ વિડીયોમાં આપણે લક્ષ્મી માતાના શક્તિશાળી અને ચમત્કારિક એવા બે સ્તોત્ર પાઠ કરવાના છીએ. એટલે કે શ્રી સુક્તમનો પાઠ અને શ્રી કનકધારા સ્તોત્રનો પાઠ. કહેવાય છે કે આ બે સ્તોત્ર એવા છે કે જે નિત્ય કરવાથી માતા લક્ષ્મીજીને પ્રસન્ન કરી શકાય છે. અને તેના સિવાય પછી બીજું કંઈ પણ કરવાની જરૂર રહેતી નથી. તો આજે આપણે આ બંને પાઠ એક જ વિડીયોમાં કરવાના છીએ. તો આપ સૌ લોકો પણ અમારી સાથે આ પાઠ કરજો. આ વિડીયોમાં આ પાઠ લખેલો પણ છે કે જેથી કરીને આપ સાંભળતાની સાથે વાંચી પણ શકશો. તો આવો, હું આપનો જાજો સમય ન લેતા શ્રી સુક્તમના પાઠથી આપણા આ વિડીયોની શરૂઆત કરીએ. तो बोलिए लक्ष्मी मात की जय. ओम महालक्ष्मी नमः. अतः श्री सूक्तम पाठ. हरि ओम. हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदोम आवह. ताम आवह जातवेदो लक्ष्मीमन्पगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्. अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपैहये श्रीर्मदेवीर्जूषतां. कांसोस्मितां हिरण्यप्राकारां आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपैहये श्रियम्. चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां. तां पद्मनीमिं शरणमहं प्रपद्ये अलक्ष्मीर्मिनश्यतां त्वां वृणे. आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः. तस्य फलानि तपसानुदन्तु मायान्तराश्च बाह्या अलक्ष्मीः. उपैतु मां देवसखः कीर्तिश्च मणिना सह. प्रादुर्भूतोऽस्मि राष्ट्रे अस्मिन् कीर्तिमृद्धिं ददातु मे. क्षुत्पिपासामलां जयेष्ठाम् अलक्ष्मीं नाशयाम्यहम्. अभूतिं समृद्धिं च सर्वां निर्णोद मे गृहात्. गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम्. ईश्वरीगं सर्वभूतानां तामिहोपैहये श्रियम्. श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु. मनसः काममाकुतिं वाञ्छः सत्यमसीमहि. पशूनागं रूपमन्यस्य मयि श्रीः श्रयतां यशः. कर्दमेन प्रजा भूता मयि सम्भव कर्दम. श्रियं वांसय मे कुले मातरं पद्ममालिनीम्. आपः सृजन्तु स्निग्धानि चिक्कलितवश मे गृहे. नीचदेवीं मातरं श्रियं वांसय मे कुले. आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं. चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदोम आवह. आर्द्रां यहं करिणीं यष्टिं सुवर्णां हेममालिनीं. सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो ममावह. ताम आवह जातवेदो लक्ष्मीमन्वगामिनीं.
यस्यां हिरण्यं प्रभुतं गावो दास्योश्वान्विन्दयं पुरुषानहम् यस्सुच्चिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम् श्रियः पञ्चदशर्चं च श्रीकाम सततं जपेत् आनन्दः कर्दमश्चैव चिक्कलित् इति विश्रुतः ऋषयस्ते त्रयः पुत्रः स्वयं श्रीरेव देवता पद्मानने पद्म ऊरु पद्माक्षी पद्मसंभवे त्वं मा भजस्व पद्माक्षी येन सौख्यं लम्भाम्यहम् अश्वदाहि च गोदाहि धनदाहि महाधने धनं मे जुषतां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्तस्वाजाविगोरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानं सूर्याभाक्श्रियमीश्वरीं चन्द्रसूर्याग्निशर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्योधनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वेनतेय सोमं पीबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनी न क्रोधो न च मात्सर्यं न लोभो न शुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षतु ते विभावरे दिवो अभ्रश्य विद्युतः रोहतु सर्वबीजान्याव ब्रह्मद्विषोज्जहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदडायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व या सा पद्मासनस्था विपुलकटितटी पद्मपत्रयताक्षी गम्भीरावर्तनाभिः स्तनवर्णमिता शुभ्रवस्तोत्तरीया लक्ष्मीर्दिव्ये गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लौकैकदीपाङ्कुरां श्रीमन्मदकटाक्षलब्धविभवबृहेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीः सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशोपासंभितिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं ताम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तु ते ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यमाविदात् शोभनां महीयते धान्यं धनं पशुं बहुपुत्रलाभं सत्संवत्सरं दीर्घमायुः ॐ शान्तिः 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 इति श्री सूक्तम पाठ। तो बोलिए श्री लक्ष्मी मात की जय। अतः श्री कनकधारा स्तोत्रम् अंगं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पाङ्गलीला
माङ्गल्यदास्तु मम मङ्गलदेवताया मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्र प्राप्रणिहितानि गतागतानि मालाद्रशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया विश्वामरेन्द्रपदविभ्रमदानदक्ष मानन्दहेतुरधिकं मुरविद्विषोऽपि ईसन्निषिद्धतु महि क्षणमीक्षणार्ध मिन्दीवरोदरसहोदरमिन्दिराया आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्षं नेत्रं पूत्यै भवेन्मम भुजङ्गशयाङ्गनाया बाह्यन्तरे मधुजितश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमा वहतु मे कमलालयाया कालाम्बुदालिललितोरसिकैटभारेर्धाराधरे स्फुरति या तडिदङ्गनेव मातु समस्तजगतां महनीयमूर्ति भद्राणि मे दिशतु भार्गवनन्दनाया प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेतदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकाया दद्याद्ययानुपवनो द्रविणाम्बुधारम् अस्मिन् किञ्चन विहङ्गसि सौविष्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाह इष्टाविशिष्टमतयोऽपि ययादयाद्र द्रष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रहष्टकमलोदरदीप्तिरीष्टं पुष्टिं कृषिष्ट मम पुष्करविष्टराया गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्वणायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमो अस्तु न्यालिकनिभाननायै नमो अस्तु दुग्धोदधि जन्मभूत्यै नमो अस्तु सोमामृतसोदरायै
નમો અસ્તુ નારાયણ વલ્લભાયે સંપત્કરાણિ સકલેન્દ્રિયનંદનાની સામ્રાજ્યદાન વિભવાનિ સરોરુહાક્ષી ત્વદ્વંદનાનિ દુરિતાહરણોદ્યતાની મામેવ માતરનિશં કલયન્તુ માન્યે યત્કટાક્ષસમુપાસના વિધિઃ સેવકસ્ય સકલાર્થ સંપદઃ સંતનોતિ વચનાંગમાનસૈસ્ત્વં મુરારિહૃદયે સવરિં ભજે સરસીજનીલયે સરોજહસ્તે ધવલतं માસુકગંધમાલ્યશોભે ભગવતી હરિવલ્લભે મનોજ્ઞે ત્રિભુવનભૂતિકરી પ્રસિદ્ધ મહ્યમ દિગ્ધસ્તિભિः કનકકુંભમુખાવસૃષ્ટ શર્વાહિની વિમલચારુજલપ્લુતાંગીં પ્રાતર્નમામિ જગતાં જનનીમશેષ લોકાધિનાથ ગૃહિણી મમૃતાબ્ધિપુત્રીં કમલે કમલાક્ષવલ્લભે ત્વં કરુણાપુરતરંગિતેરપાંગૈ અવલોક્ય મમ કિંચનાનાં પ્રથમં પાત્રમકૃત્રિં દયાયા સ્તુવન્તિ યે સ્તુતિભિરમુભિરન્વહં ત્રયીમહિં ત્રિભુવન માતરં રમામ ગુણાધિકા ગુરુતર ભાગ્યભાગીનો ભવન્તિ તે ભુવિ બુધ ભાવિતાસ્યાઃ ઇતિ શ્રી કનકધારા સ્તોત્રમ. બોલીએ લક્ષ્મી માત કી જય. તો મિત્રો, આશા છે કે આપ સૌ લોકોએ અમારી સાથે શ્રી સૂક્તમ અને કનકધારા સ્તોત્રનો પાઠ કર્યો હશે અને નિત્ય કરતા રહેશો. તો આ વિડીયો પસંદ આવ્યો હોય તો લાઈક કરી તમારા મિત્રોને મોકલી, અમારી ચેનલમાં નવા હોય તો સબસ્ક્રાઇબ કરવાનું ભૂલતા નહીં કે જેથી આવનાર અવનવા વિડીયો આપ સૌને મળતા રહે. તો આ સાથે હવે મને રજા આપો, મળીશું ફરીથી એક નવા વિડીયોમાં. ત્યાં સુધી આપ સૌ લોકોને અમારી ચેનલના જય શ્રી કૃષ્ણ. ધન્યવાદ. મારી સાથે જોડાઈ રહેવા બદલ, મને સાંભળવા બદલ આપ સૌ લોકોનો ખૂબ ખૂબ આભાર.